ओम नमो भगवते वासुदेवाय। ओम कृष्णाय परब्रह्मणे नमः। अथ चतुर्थं दशकम् अष्टाङ्गयोगवर्णनम् योगसिद्धिवर्णनम् च। कल्यतां मम कुरुष्व तावतीं कल्यते भवतुपासनैयया स्पष्टमष्टदविधयोगचर्यया पुष्टया तव तुष्टिमाप्नुयाम्। ब्रह्मचर्यददादिभिर्यमैराप्लवादि नियमश्च भाविताः कुर्महे दृढममि सुखासनम् पङ्कजात्यमपि वा भवत्पराः सारमन्त्रनुचिन्त्य सन्ततम् प्राणवायुमभियम्य निर्मलाः इन्द्रियाणि विषयादताभकृत्यास्मगे भवतु पासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतः तारये मदिषणा मुहुर्मुहुः केन भक्तिरसमन्त्ररात्रताम् उद्वहेमवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरम् त्वत्पपुस्तुचिरशीलनावशात् आश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वमाश्रयाः ध्यायतां सकलमूर्ति वितृषीम् उन्मिषन् मधुरता कृतात्मनां सान्द्रमोदरसरूपमान्तरम् ब्रह्मरूपमयि देव भासते तत्समास्वदनुरूपिणीं स्थितिम् त्वत्समाधिमयि विश्वनायक आश्रिता पुनरपरिच्छुदौ आरभेमगि च धारणादिकम् इत्थमप्यसन निर्बलोल्लसत् परात्मसुखकल्पितोत्सवा तत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलिताङ्कथाः सञ्जरेम सुखनारदादिवत् त्वत्समाधिविजये तु यः पुनर्मङ्क्षुमोषरजिगक्रमेण वा योगवश्यमनिलं षडाश्रयैर्हृन्नयत्यजशुषुम्नया शनैः लिङ्कतेऽहमपि सन्त्यजन्नतः लीयते त्वयि परे निराग्रहः ऊत्वलोककुतुककीदुमूर्तदः सार्धमेव करणै निरीयते अग्निवासरवलक्षपक्षगै रुत्तरायणजुषा च दैवतैः प्राभिदो रविपदं भवत्परः मोदवान् तव पदान्तमीयते आस्थितोदमकरालये यदा शेषवक्तदहनोष्मणात्यते ईयते भवतु पार्श्वयस्तदा वेदसः पदमनः पुरैव वा तत्र वा तव पदे तवा वसन् प्राकृतप्रलययेति मुक्तदाम् स्वेच्छया खलु पुरा विमुच्यते सौविभित्य जगदण्डमोजसा तर्षचर्तिरि भयो मघोनिल व्योमकत् प्रकृतिसप्तकावृत्तिः तत्तदात्मकतया विशन्सुखी याति ते पदमनावृतौ विभो अर्चिरादिगतिमिश्रुषि व्रजन् विच्युतिन्न भजते जगत्पदे सच्चिदात्मक भवद्गुणोदयान् उच्चरन्दमनिवेश पाहि माम्। श्रीमन्नारायणीये अष्टाङ्गयोगवर्णनम् योगसिद्धिवर्णनम् च चतुर्थं दशकं समाप्तम्। नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते इति पञ्चमं दशकम् विराट् पुरुषोत्पत्तिवर्णनम्। व्यक्ताव्यक्तमिदन्न किञ्चिदभवत् प्राक्प्राकृतः प्रक्षये मायायाङ्गुणसाम्यरुत्तविकृतौ त्वय्या कदा याल्लयम् यो मृत्युश्च तदामृतम् च समभून्नाप्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यता किल परानन्द प्रकाशात्मना कालकर्म गुणाच्च जीवनिवहा विश्वञ्च कार्यौ विभो चिल्लीलारदिमेष तत्त्वयि तथा निर्लीनता माययुः
तेषां नैव वदन्त्यसत्त्वयि भोः शक्त्यात्मनादिष्टताम् नो चेत् किं गगनप्रसूनसदृशां भूयो भवेत् सम्भवः एवञ्च द्विपरार्थकालविगता वीक्षांसि चुक्षात्मिकां बिभ्राणे त्वयि शुक्षुभे त्रिभुवनि भावाय माया स्वयं मायादः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विततुस्तस्या सहायक्रियाम् माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् वेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधितात भवता संजोदिता च स्वयं माया सा खलु भुक्तितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधान स्वयं जीवेऽस्मिन् खलु निर्विकल्पमहमित्युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहत् तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोदिबहुल विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात्र वितता मासाद्य वैकारिकः बोधैस्तैजसतामसाविति भवन् नात्येन सत्त्वात्मना देवानिन्द्रियमानिनोत्कृतदिशा वा नार्कपार्श्वस्विनः भग्नीन्द्राच्युतमित्रकान् विदुविधि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिलत् चित्ताख्यवृत्त्यन्वितम् तच्चान्तःकरणौ विबोधवबलात् सत्त्वांश एवासृजत् जातस्तैजसदोदशेन्द्रियगणस्तत्तांश शांशात् पुनः तन्मात्रन्नभसो मरुत्पुरपते सप्तो जनित्वद्बलात् सप्ताद्व्योम तदा ससज्जित विभो स्पर्शन्ततो मारुतम् तस्माद् रूपमतो महोदचरसम् तोयञ्च गन्धम् महीम् एवं माधव पूर्वकलना तात्यात्य धर्मान्वितम् बोधग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्तदेन्द्रियगणा देवाक्ष जाता पृथक् नेषे कुर्पुवनाण्टनिर्मितवितौ तैवैरमीभिस्तदा त्वं नानाविधसुक्तिभिर्नुत गुणस्त्वान् तत्त्वान्यमूल्याविषम् चेष्टा शक्तिमुदीर्यता निकटयन् हैरण्य मण्डव्यताः अण्डन् तत्खलु पूर्वसृष्टसलिले दिष्टः सहस्रं समाह निर्बिन्दन्न कृदाश सदुद्दश जगद्रूप विराडाह्वयम् साहस्रैकरपादमूत्वदिवहै निःशेष जीवात्मकः निर्बाधोऽसि मरुत्पुरादिपसमां त्रायस्व सर्वामयात् विराट पुरुषोत्पत्ति वर्णनम् नाम पंचमं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते अथ षष्ठं दशकं विराट्जेकस्य जगदात्मत्ववर्णनम् एवं चतुर्दश जगन्मयतां कथस्य पातालमीश तव पादतलं वदन्ति पादोद्वदेशमपि देव रसातलन्ते कुल्बद्वयं खलु महातल मद्बुधात्मन् चङ्गे तलातलमतो सुतलं च जानु किञ्चोरुभागयुगलौ विदलातले द्वे चोणीतलं जगनमम्बरमङ्गनाभिः पक्षश्चक्रनिलयस्तव चक्रपाणे ग्रीवामगस्तव मुगञ्च जनस्तपस्तु पालं चिरस्तव समस्तमयश्च सत्यम् एवं जगन्मयतनो जगजाश्रितैरप्यन्यग्निभक्तवपुषे भगवन् नमस्ते त्वत्ब्रह्मरन्ध्र पदमीश्वर विश्वगन्त
छन्दांसि केशवगना सत्त्व केशपाशाः उल्लासि चिल्लियुगलन्त्रिगिणस्य गेकम् पक्ष्माणि रात्रिदिवसौ सविता च नेत्रे निःशेष विश्वरचना च कटाक्षमोक्षः कर्णौ दिशोऽस्मि युगलन् तव नासिके द्वे लोभत्रवे च भगवन्नदरोत्तरोष्टौ तारागणाश्च दशनाश्च मनश्च दंश्रा मायाविलासहसितं स्वसितं समीरः जिह्वा जलौ वचनमेष सगुन्तपङ्क्तिः चित्तादयस्वरगणा मुगरन्दमग्निः देवा पुजास्तनयुगौ तव धर्मदेवः पृष्टं त्वधर्मैकदेव मनः सुधांशुः अश्वक्तमेव हृदयाम्बुजमम्बुजाच्च कुक्षिसमुद्रनिभगा वसनन्तु सन्ध्ये क्षेप प्रजापतिरसौ वृषणौ च मित्रः शोणीस्थलं मृगगणा पदयो नकास्ते हस्तुष्सैन्दवमुखा गमनन्तु कालः विप्रादिवर्णभवनौ वदनाब्जबाहुचारूरुयुग्मचरणं करुणाम्बुदे ते संसारचक्रमयि चक्रधर क्रियास्ते वीर्यं महागणोऽस्ति कुलानि शैलाः ज्ञाट्यः सरित्समुदयत सावश्चरोमदीयातिथौ वपुरनि वचनीयमीश ये गृग्जगन्मय बभुस्तव कर्म भाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्तरात्मवपुषे विमलात्मने ते वादालयाधिपनमोऽस्तु निरन्दिरोगान् षष्ठं दशकं समाप्तम् विराट्देहस्य वर्णनं नाम षष्ठं दशकं समाप्तम् नारायणाखिल गुरो भगवन्नमस्ते नारायणाखिल गुरो भगवन्नमस्ते अथ षष्ठमं सप्तमं दशकं हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं च एवं देव चतुर्दशात्मक जगद्रूपेण जातः पुनः तस्योद्भवं खलु सत्यलोकनिलये जातोऽसि ताता स्वयं यं शंसन्ति हिरण्यगर्भमखिल त्रैलोक्यजीवात्मकं यो भूस्फीदरजो विकार विकसन् नानासु सुक्षारसः सोऽयौ विश्वविसर्गतत्तहृदय सम्भष्यमान स्वयं बोधं कल्वनवाप्य विश्वविषयं चिन्ताकुलस्तस्तिवान् तावद्धं जगतां पदे तव तवे एवं हि वैखायसीं वाणीमेनमशिश्रवं श्रुतिसुखां कुर्वं स्तव प्रेरणां कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षुद्वीक्ष किमप्यनीक्षित पदा वाक्यातमुत्पश्यता दिव्यौ वर्षसहस्रमात्त तपसा तेन त्वमाराधितः तस्मै दर्शितवानसि सुनलयौ वैकुण्ठमेकाद्भुतम् माया तत्र कदापि नो विकुरुते पादे जगद्भ्यो बहिः शोकक्रोधविमोहसात्त्वसमुखा भावास्तु दूरं कटाः सान्दान्तजरी च यत्र परमज्योति प्रकाशात्मके तत्ते धाम विभावितौ विजयते वैकुण्ठरूपौ विभो यस्मिन् नाम सदुर्भुजा हरिमणिश्यामावदात् विशः नानापूर्णरत्नदीपितदिशो राजद्विमानालयाः भक्तिप्राततदा विदोन्नतपदा दिव्यन्ति दिव्या जनाः तत्ते धाम निरस्त सर्वशमलौ वैकुण्ठरूपं जयेत् नाना दिव्यवधूनर्विवृता विद्युल्लता तुल्यया विश्वोन्मादन कृत्यगात्रलतया विद्योदिदा शान्तरा त्वत्पादाम्बुज सौरपैककुतुक लक्ष्मी स्वयं लक्ष्यते यस्मिन् विस्मयनीय दिव्य विभवन् तत्ते पदन्ते हि मे तत्रैवं प्रतिदर्शिते निजपते रत्नासनाध्यासितं
पास्वत्कोटिलसत्किरीटकडकाख्याकल्पदी प्रकृति श्रीवत्साङ्गिदमात्तकौस्तुभमणि छायारुणं कारणं विश्वेषां तव रूपमैक्षदविधि सत्ते विभो पादु मे कालाम्बोधकलाय कोमलरुचि चक्रेण चक्रं दिशाम् आवृण्वानमिदारमन्दहसितस्यन्तप्रसन्नाननम् राजकम्बुकदारि पङ्कजधर श्रीमद्भुजामण्डलम् षष्ठुदुष्टिकरौ वपुस्तव विभो मत्रोगमुद्वासये दृष्ट्वा सम्प्रमः कमल भूस्त्वत्पादपादोरुहे हर्षावेशवशौवतो निविद प्रीत्या कृदाति भवन् ज्ञानास्येव मनीषितं मम विभो ज्ञानं तदा पादय द्वैताद्वैतभवस्वरूप परमित्या चष्टत्तं त्वां भजे आदाम्रे चरणे विनम्रमततम् हस्ते न हस्ते स्पृशन् बोधस्ते भविता न सर्गविधिः बन्धोऽपि सञ्जायते इत्याभाष्यगिरं प्रदोष्य नितरां तच्चित्तगूढस्वयं सुष्ठौ तं समुदरयः स भगवन्नुल्लासयोर्यागताम् श्रीमद् हिरण्यगर्भोत्पत्तिवर्णनं वैकुण्ठदर्शनं चेति सप्तमं दशकं समाप्तं नारायणाखिल गुरो भगवन् नमस्ते नारायणाखिल गुरो भगवन् नमस्ते